इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका मुदिता वेतालः। मुख्य वार्ताः। प्रधानमन्त्री पैरालिम्पिक क्रीडकान् उक्तवान् यत् ते खेलात् इतर क्षेत्राणां बालान् यूनः च प्रेरयन्त्। देशे परिवर्तनम् आनेत्ं तेषां सहायतां कुर्वन्त्। भूपेन्द्रः रजनीकान्त पटेलः गुजरातस्य नवः मुख्यमन्त्री भविष्यति। देशे साम्प्रतं यावत् 74 कोटितः अपि अधिकेभ्यः लाभार्थिभ्यः कोरोना सूच्यौषधं प्रदत्तम्। अपि च वर्तमान समये देशे स्वस्थता मितिः समेध्य 97.51% अस्ति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थयन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, असावधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानता अपि। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी पैरालिम्पिक क्रीडकान् उक्तवान् यत् ते आजादी का अमृत महोत्सवस्य आयोजनाय खेलेभ्यः पृथक् क्षेत्रीय बालानां चयनं कुर्वन्तु, यूनः प्रेरयन्तु, अथ देशे परिवर्तनम् आनेतुं तेषां सहायतां कुर्वन्तु। तेन कथितं यत् क्रीडकाः भूरि परिश्रम बलेन प्रसिद्धाः जाताः, अतः जनाः तेषाम् अनुकरणं करिष्यन्ति, विचारान् च स्वीकरिष्यन्ति। इत्थं क्रीडकाः देशे परिवर्तनस्य दिशि महत्वपूर्णां भूमिकां निभालयितुं शक्नुवन्ति। प्रधानमन्त्री क्रीडकान् परामृष्टवान् यत् सदैव सकारात्मकं चिन्तयन्तु, भवताम् उपलब्धिः देशस्य समेषां क्रीडकानां मनोबलं वर्धयिष्यन्ति, क्रीडकेभ्यः सर्वविधः सहयोगः प्रदास्यते इत्यपि आश्वासितवान् प्रधानमन्त्री। अत्रावसरे पैरालिम्पिक क्रीडकाः अपि स्वीयान् अनुभवान् प्रकाशितवन्तः। सहायतायै प्रोत्साहनाय च प्रधानमन्त्रिणः प्रशंसां कृतवन्तः। क्रीडकाः उक्तवन्तः यत् खेलावधौ अन्यदेशानां क्रीडकाः अपि उक्तवन्तः यत् भारतीय क्रीडकेभ्यः गौरवस्य विषयः अस्ति यत् प्रधानमन्त्री स्वयं क्रीडकैः समं संवादं करोति। ध्येयं यत् भारतेन ऐषमः पैरालिम्पिक खेलासु सर्वाधिक क्रीडकाः प्रेषिताः आसन्। अथ भारतेन 19 पदकानि विजित्य इतिहासः रचितः। भूपेन्द्रः रजनीकान्त पटेलः गुजरातस्य नवः मुख्यमन्त्री भविष्यति। निवर्तमानः मुख्यमन्त्री विजयः रूपाणी भाजपा दलीयोपवेशने भूपेन्द्रः रजनीकान्त पटेलस्य नाम मुख्यमन्त्रित्वेन परामृष्टवान् आसीत्, यत् हि सर्वसम्मत्या दलेन स्वीकृतम्। भाजपा दलस्य केन्द्रीय पर्यवेक्षकः नरेन्द्र सिंह तोमरः आधिकारिक रूपेण श्री पटेलं भाजपा विधायी दलस्य नेतृत्वेन उद्घोषितवान्। आसनमिदं अहमदाबादस्य घाटलोडियायाः अस्ति। सूचनानुसारं भूपेन्द्रः रजनीकान्त पटेलः अद्य सायं गुजरातस्य राज्यपालं मेलिष्यति। देशे साम्प्रतं यावत् 74 कोटितः अपि अधिकेभ्यः लाभार्थिभ्यः कोरोना सूच्यौषधं प्रदत्तम्। केन्द्रीय स्वास्थ्य मन्त्रालयस्य अनुसारं कोरोना महामार्याः प्रतिसंघर्षे एषा बृहती सफलता अस्ति। गतदिने 86.27 लक्षोत्तर 270 कोटितः अपि अधिकाः जनाः सूच्यौषधं प्राप्तवन्तः। स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् अत्रान्तरे
28,000+ अधिकेष् जनेष् संक्रमणस्य प्ष्टि अभवत्। साम्प्रतं देशे 84,000+ संख्यकानां जनानां उपचार प्रचलति। वर्तमान समये स्वस्थतामिति समेध्य 97.51 परिमिता अस्ति। संस्कृत वार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चल दूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। उपराष्ट्रपतिः एम वेंकैया नायडुः अद्य भारतस्य प्रसिद्ध साहित्यकाराय महाकवये सुब्रह्मण्य भारती वर्याय श्रद्धांजलिम् अर्पितवान्। एकस्मिन् आमुखपटले प्रकाशिते सन्देशे श्री नायडुः उक्तवान् यत् सुब्रह्मण्य भारती बहु आयामी प्रतिभा सम्पन्नः आसीत्। देशे चिकित्सा स्नातक पाठ्यक्रमेष् प्रवेशाय एषमः राष्ट्रिय पात्रता अथ प्रवेश परीक्षा नीट यूजी इत्याख्या आयोजिता। अत्रान्तरे कोरोना नियमानां पालनं सावधानतया अभवत्। राष्ट्रिय परीक्षाभिकरणेन 200 नगराणां विभिन्नेष् केन्द्रेष् परीक्षायाः आयोजनं कारितम्। मध्याह्ने 2 प्रारभ्य सायं 5 यावत् परीक्षा आयोजिता। देहल्याः मुख्यमंत्री अरविन्द केजरीवालः अद्य पुनरेकवारं आम आदमी पार्टीति दलस्य प्रमुखत्वेन चितो जातः। दलस्य राष्ट्रिय कार्यवाहकः अस्मै सर्वोच्च पदाय केजरीवालं सर्वसम्मत्या चितवान्। तत्रैव पंकज गुप्ता पुनः दलस्य राष्ट्रिय सचिवपदं सम्भालयिष्यति। अथ एनडी गुप्तायै कोषाध्यक्षस्य कार्यभारः प्रदत्तः। उत्तराखण्डस्य कांग्रेसदल विधायकः राजकुमारः अद्य भारतीय जनता पार्टीति दले सम्मिलितवान्। नवदिल्ल्यां केन्द्रीय मन्त्री धर्मेन्द्र प्रधानः उत्तराखण्डस्य मुख्यमन्त्री पुष्कर सिंह धामी भारतीय जनता पार्टीति दलस्य प्रदेशस्य एकांशाध्यक्षः मदन कौशिकः सांसदः अनिलः बलूनी अथ अन्ये चापि नेतारः उपस्थिताः आसन्। केन्द्रीय नागरिक उड्डयन मन्त्री ज्योतिरादित्यः सिन्धिया देशे मेडिसिन फ्रॉम द स्काई समानानां अभिनव परियोजनानां विकासं समीहते। तेलंगानायाः विकराबादे गतदिने सः मेडिसिन्स फ्रॉम द स्काई योजनायाः शुभारम्भं कृतवान्। योजनानुसारं सूच्यौषधादि औषधीनाम् आपूर्तिः ड्रोन माध्यमेन प्राथमिक स्वास्थ्य केन्द्रेष् भविष्यति। जापान वियतनाम देशौ एकं नवं सन्धिपत्रं हस्ताक्षरितवन्तौ। एतदनुसारं जापाने निर्मितानां रक्षोपकरणानां अथ प्रौद्योगिक सम्बद्धानां वस्तूनां हनोई नगराय निर्यातं भविष्यति। जापानस्य विदेशमन्त्री उक्तवान् यत् वियतनाम देशेन सह सहयोगपरम् एतत् सन्धिपत्रं गतदिने हस्ताक्षरितम्। तेन कथितं यत् भूयोपि सहयोगं वर्धयितुं देशद्वयं प्रतिबद्धमस्ति। न्यूयॉर्क नगरे अद्य आयोजयिष्यमाणायाम् अमरीकीय ओपन टेनिस प्रतियोगितायां शीर्ष वरीयता प्राप्तः नोवाक जोकोविच, द्वितीय वरीयता प्राप्तेन रूसस्य डेनिल मेदवेदेव अत्यमुना समं क्रीडिष्यति। अपरत्र ब्रिटेनस्य एम्मा रादुकानु कनाडादेशस्य लेला फर्नांडिस इत्येनां पराभूय महिलैकल वर्गीयां स्पर्धां विजितवती। विगतेभ्यः 53 वर्षेभ्यः प्रथमा इयं ब्रिटेन महिला अस्ति या स्पर्धाम् इमां विजितवती। ब्रिटेनस्य महारागी एलिजाबेथ इत्येषा सफलतायै रादुकानुं वर्धापितवती। तया कथितं यत् एषा सफलता तस्याः कठिन परिश्रमस्य समर्पणस्यैव परिणामभूता। इति वार्ताः।